प्रजापतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातु भेषजो शन्नोऽस्तद्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राच्यान्हि देवार्पितो मार्जयन्तान् दक्षिणायान्ति शिशिमासाः पितरो मार्जयन्ताम् मृगीत्यान् ऋषिगृहाः पशवो मार्जयन्तान् दिश्याप औषधयो वनस्पतयो मार्जयन्तामूर्ध्वायाम् ऋषियज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामदोधराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायान् निहितोऽश्यचन्द्रोः तमकृतम् पश्यति वेदसागो धातुः प्रसादान् महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोका एषु चलन्ति प्राणा गुहाशयाम् निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्मास्यन्धन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाश्च येनैह भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां नागस्वधिर्वनानागो सोमः पवित्रमत्येतिरेभन् अजावेगां लोहितशुक्लकृष्णां बह्वीं प्रजां जनयन्ति गोसरूपाम् अजोक्येगोजुषमानो निषेधेजहात्येन भुक्तभोगामजोऽन्यः अहंसद्वरसद्वरसद्योदावेदिशदतिर्नोनसद्वारसद्रसज्ञो यस्माज्जातारपरादेव किं जनासया विवेश भुवनानि विश्वा प्रजापतिः प्रजया संविधानस्त्रीणि द्योतिगोषि सतते षोडशी विधर्तारगो हवामहे वसोः कविद्वनादिनः सवितारम् रजक्षसम् अत्यानो देव सवितः प्रजावत्सावे सौभगम् पराजश्वप्रियगोषुवा विश्वानि देव सवितर्दुरिदानि पराशुवाम् यद्भद्रम् तन्महाशुवाम् मधुवातारुतायते मधुक्षरन्ति सिन्धवः शुभगो शुभम् उपचारामृणान् महाविश्वक्सेनान् महापुरपाजर्गर्वोपचारां दोपयामि स्वामिनः प्रीत्यर्थं द्रव्यार्चनं करिष्ये ओम शुचिवो हव्यामरदशुचेनागं शुचिगं हिरां यद्धरगो शुचिभ्यः अर्धरेण सत्यव्रतसावायन् श्रीजन्मानश्रुजयः पावकाः अग्निमीले पुरोहितयज्ञस्य देव मृत्युजो होदारं रत्नधातावम् ऋग्वेदमावाहयामि इषेत्वोद्येत्वा वायवस्थो वायवस्थदेवो वत्सविदा प्राप्यतु श्रेष्ठतमाय कर्मणे ऋग्वेदमावाहयामि क्षीरे शन्नो देवीरभिष्टयावो भवन्तु वेदये शनियोरभिस्रवन्दनः क्षीरे अथर्वणवेदमावाहयामि इन्द्रायाम् सृजेदादसृजानिरजाय सृजं वयोजरितुभ्यो दधाति श्रियमधानामृतपमायं भवन्ति सत्यासविधा विदद्रो हरिद्रायां श्रियमावाहयामि मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसस्यां श्रोत्रं विष्णुर्मनः गन्धे पृथिवीमावाहयामि वन्दे नर्तना देवा वसवस्त्रिवृतार्धवं रथं फलेन तेजसा हविरिन्द्रे पयोदतुः ग्रीष्मेण देवार्दना रुद्राः पञ्चदशे स्तुतो अर्दूनावाहयामि आवाहि देवताभ्युर्पुण्यमावाहयामि आवाहि देवताभ्यो नमः आसनं परिकल्पयामि वाद्यं समर्पयामि अर्घ्यं समर्पयामि आजमनीयं समर्पयामि नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि दिव्यश्रीचन्दनं समर्पयामि धूपमाध्यापयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आजमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि आजमनीयं समर्पयामि ताम्बूलान्तं सर्वोपचारान् समर्पयामि मङ्गलनीराजनं दर्शयामि ओं कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् द्रव्याराधनदेवताभ्यो नमः सर्वोपचारान् समर्पयामि
నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః అస్యాం శుభతితో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య పర వ్యూహ విభవ అంతర్యామి అర్చ స్వరూపిణః శ్రీభూనీల సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం త్రిదినాద్వర ప్రయుక్త వసంతోత్సవ కర్మ కరిష్యమానః తృతీయ దినే మాధ్యాహ్నకాలే స్వామినః ప్రీత్యర్థం విశేష స్నపనం కరిష్యమానః అస్య యజమానస్య శ్రీ విష్ణుగోత్రోద్భవస్య వెంకటేశ్వర నామదేశ ధర్మపత్ని సమేతస్య వరలక్ష్మీ నామ్న్యాః ఈశ్వర నితిన్ నామధేశ వెంకటసాయి మనోజ్ఞ నామ్న్యాః హేమచంద్ర నితిన్ నామదేశ మమ అనుకోండి సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం స్వామినః తృప్త్యర్థం విశేషతః విశేష స్నపనం ఆచార్య ముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు మనోభీష్టఫల సిద్ధిరస్తు సుమంగళీ భవ సార్ రండి శుద్ధి చేసుకోండి పవిత్రం పాపనాశనం దేవకార్యముద్మస్మాదస్మాత్ శివం మే స్యా తతశాంతి ప్రయచ్చమే అక్షతర వాసం చేసి వెనక్కి వేసుకోండి చెప్పండి శ్రియ కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః అస్యాం శుభతితో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదేః వాళ్ళ సంకల్పం తీసుకోండి పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీభూనీల సమేతస్య రామచంద్ర స్వామినః శ్రీ రుక్మిణీ సత్యభామ సమేత కృష్ణ స్వామినః త్రిదినాద్వర ప్రయుక్త వసంతోత్సవ కర్మ కరిష్యమానః తృతీయ దినే మాధ్యాహ్నకాలే విశేష స్నపనం కరిష్యమానః యజమానస్య రేజల్లగోత్రోద్భవస్య రమణీయ నామదేశ ధర్మపత్న్యారజిత విష్ణు వైష్ణవి పోలమ్మ నామ్యాః సహ కుటుంబానాం అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం వసంతోత్సవ కర్మణి వసంతోత్సవ కర్మణి విశేష స్నపనం ఆచార్యముఖేన అహంకారిష్యే సర్వం శ్రీనివాసార్పణమస్తు పవిత్రంగా చేసి ముడి ఉపదేశించండి యజమాన సాయుష్యాభివృద్ధిరస్తు వాద్యం
पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यधिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः वन्नेनातिरोहति एतावानस्य महिमा जायागश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वन्व्यक्रामते शनानसरे अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा यज्ञस्तस्मादजायत तस्मादश्व अजायन्त भजादः गावो हयग्निर्हे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः व्यकल्पयन् मुखङ्गिमस्य कौ बाहु आवोरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् राजन्यकृतः ऊरो ददत्यजत्वैष्यः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः अक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत भ्या आसीदन्तरिक्षम् यो समवर्तत आभ्याम्भो निर्दिश श्रोत्राते तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन यदासे भाता पुरस्ताद्यमुदजहर प्रविद्वान् प्रदिशश्च दस्रः तमेवं विद्वानमृत इह भवति पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनकं महिमानः सचन्ते तत्र
आद्याः सन्ति देवाः अभ्यः सम्भूत पृथिव्यै रथश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टविदधद्रूपमेति पुरुषस्य विश्वमाधारमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति अन्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः राजमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां फलमिच्छन्ति वेधसः यो देवेभ्य आतपति देवानां पुरोहितः भोजो देवेभ्यो जातः रुचाय ब्राह्मणे प्रजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्याते स्य देवा असन्वरे प्रीश्च ते लक्ष्मीश्च पत्न्यौ रात्रे पार्श्वे नक्षत्राणि रूपम् श्रीणौ यातम् इष्टं मणिषाण महिषाणा सर्वं मणिषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भुवम् विश्वन्नारायणं देवमक्षरं परमं प्रभुम् विश्वतः परमं नित्यं विश्वन्नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपीतावयस्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवास्वरा नीमारशोकवर्तन्वि पीताभास्य तनोपमा शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवस्ते द्रस्सोऽक्षर परमस्वराट् सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् नारायणाय
जनाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णु परमस्य वित्से विचक्रमे पृथिवीमेष एत्राज विष्णुर्मनुषेदशस्यन्न ध्रुवास अत्यकीरयो जनतः क्षितिगुं सुजनिमाचकार प्रत्येव पृथिवीमेष क्रमे सतर्च सम्महित्वा प्रविष्णुरस्तुडवशत्वबीजाने यस्य स्थविरस्य नाम अतो देव अवन्तु न यतो विष्णुर्विचक्रमे सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समोधमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः धर्माणि धारयन् विष्णुः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्य सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरजः चक्षुराततम् तद्विप्रासो विपन्यवो जागृभागुं सस्तमिन्धते कृष्णो परमं पदम् हिरण्यवर्णं हरिणीं सुवर्णरजतस्रजाम् इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वं रथमध्यां हस्तिनाद प्रबोधिनी देवीमुपह्वये श्रीर्मादेवी जुषताम् स्मितां हिरण्यप्राकारमर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं सीतां पद्मवर्णां त्वामिहोपह्वये श्रियम् चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टमुदारां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेन शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजात वनस्पति तव वृक्षोऽध बिल्वः फलानि तपसानुदन्तु मायान्दराजाश्च भाष्य अलक्ष्मीः उपैतु मान् देवधगः कीर्तिर्यमनिना सह दुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षपिपासामलाञ्ज्येष्ठ
प्रतिष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारेन्दुराधर्षाम् नित्यपट्टां करीषिणी ईश्वरीगुं सर्वभूतानां त्वामिहोपह्वये श्रियं मनसः काममाकुतिं वाच सत्यमटीमहि सोमां रूपमन्नस्य मजिश्रेष्ठयथा यशः कर्दमेन प्रजा भूतामजिसं भवकर्दमा स्वयं वासय मे कुले मातरं पद्ममालिनी आपत्रुजन्तु स्निग्धानि चिक्लीत वत मे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः कर्णीं यट्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं ऊर्जां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मी मनपगामिनी सां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणां पद्मप्रिजे पद्मिनि पद्महस्ते पद्मालजे पद्मदलजटा स्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्व श्रीजे जात श्रीज आनिनी जय श्रीजं वयो जरितृभ्यो ददाति यं वसा अमृतत्वमायन् भवन्ति सत्या साभिता विदद्यो श्रिय एवैनन्दश्रियामा ददाति ददमृतावषत्कृत्यं संधत्ते सन्धीयते प्रजया वसुभिः एवं वेद महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थिते देव्यदिते ग्निमन्नादमन्न ध्यायदधे आयङ्गो प्रश्निरक्रमीदसनन्मादरं पुनः पितरं च प्रजन्सुवः श्रद्धामविराजदिवाक्पतङ्गाजधिश्रिये प्रत्यत्यमहत्युभिः स प्राणादपानत्यन्तः सरगिरोचना व्यख्यन्महिषस्तुवः त्वा क्रुद्धः परोवपमन्युनायदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्व
दीपयामसि ते मन्युपरोक्तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देव वदवश्च समाभरन् मेदिनी देवी वसुन्धरास्य वसुधा देवी वासवी ब्रह्मवर्चस पितॄणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी पश्यङ्गी महोधरणी महो व्यतिष्ठा शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिधिहा राजमदे जलसज श्रियन्धाराजा सत्यन्धोपरिमेदिनी स्वपरिदत्तङ्गाय पत्नी महीं देवीं माधवीं माधवप्रिया लक्ष्मीं बृजसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धराज विद्महे सर्वसिद्ध्यै च धीमहि तन्नोऽधर प्रचोदयात् धनुर्धराज विद्महे सर्वसिद्ध्यै च धीमहि तन्नोऽधर प्रचोदयात् वन्दे श्रोतामृतस्य गोपा पुण्यमस्य उपगृणामि वाचम् महीं देवीं विष्णुपत्नीमजोर्जा अतीतिमेनागुं हविषा यजामः विष्णुरुगायो विचक्रमे महीं दिवं पृथिवी मन्तरिक्षम् तत्श्रोणैतिस्रव इच्छमाना पुण्यग्श्लाकञ्जमानाय कृण्वति हृतवती तवितराधिपत्यै वजस्मतिरन्तिराजानो अस्तु विष्णुपत्न्यघोरा शेषदासहसोऽयमनोता बृहस्पतिर्मतरिष्मतवाजु सन्धुवनवत अभिनो गृह्णन्तु शम्भो दिवो धरुण पृथिव्या अस्येषा जगतो विष्णुपत्नी शन्नो मित्रश्चं वरुणः न भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि ब्रह्म वदिष्यामि रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् वक्तारम् ॐ शान्ति शान्ति शान्तिः तन्नो मित्रश्चं वरुणः तन्नो भवत्वर्धमा न इन्द्रो बृहस्पतिः तन्नो विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव
प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशं प्रथमवादिशं सत्यमवादिशम् अन्मावीत् तद्वक्तारमावीत् आवीद्वक्तारम् शान्ति शान्ति सहना भवतु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः वदन्तु ॐ शान्ति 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 शन्नो वतः पवताम् मातरित्वा शन्नस्तपतु सूर्यः सम्भवन्तु नः सदं रात्रिप्रतिधीयता शमुशान व्योच्छतु शमदित्य उदेतु नः नः सन्दमा भव सुमृतिका सरस्वती माते व्योमसन्दृशे शिवास्तु भद्वास्तु वन्दो भूयास्ममावा स्तोच्छिस्मयवास्तु सभुजा योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म मा प्रतिष्ठाय श्चित्मह्य प्रतिष्ठः स भूयाद्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः वादवानि भेषजं विवादवाहि यद्रपः स्वगुं हि विश्वभेषजो देवानां दूत ईयसे विमो वातो वात आसिन्धोरापरावतः दक्षं मे अन्य आवतु पराण्यवतु यद्रपः ततो वा ततो गृहे व्रतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो धेहि भेषजम् ततो नो महाबहवात आवातु भेषजम् शम्भोर्मयो भूर्न हृदे प्रणआयोगं शितारिषते इन्द्रस्य गृहोऽसितं त्वा प्रपद्ये स घुसास्वः सह जन्मे अस्ति तेन प्रपद्ये भुव प्रपद्ये शुभ प्रपद्ये भोर्भुव शुभ प्रपद्ये वायुं प्रपद्येनार्तां देवतां प्रपद्ये स्मानमाखणं प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहद नजः पर्वताश्च यजावत स्वस्य स्वस्तिमान्तया स्वस्य स्वस्ति मानचारी प्राणापानौ मृत्योर्मापातं प्राणापानौ शिष्ट
वित्तं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु योभिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः मित्रो वरुणो मामहन्तामदितिः सिन्धुपृथिवी उदद्यो प्रजानश्चित्र आभुवदूति सदा वृधः सखा सजिष्टया वृता कस्त्वा सत्यो मजान मगुंहिष्ठमत्सदन्धतः हृदासिदारुजे वसु अभीषुणः सखेन मविता जरितॄण ब्रह्मवासुदिभिः वजस्सु वर्ण उपते दुरिन्द्रं प्रियमेधा ऋषयो नाधमानः नुहि भोर्धिदक्षुर्मुमुध्यस्मान् निददेव भद्रान् देवीरभिष्टय आपो भवन्तु पीतजे रभिः स्रवन्तु नः ईशानावार्यणां क्षयन्तीश्चर्षणीना अपोजाचामि भेषजम् सुमित्रान आप ओषधयः सन्तु दुर्मित्रास्तस्मै भोज सूर्योऽस्मान् द्वेष्टियं च भजन् विष्मः अपोहिष्टामयो भुवस्थान ऊर्जे दधातना महेरणज चक्षते शिवतमो रसस्थस्य भाजयते हनः क्षतिरिव मातरः अस्मारङ्गमामभोजस्य क्षयाय जिन्वथा आपो जनजठा शान्तिः दीक्षा व्याख्या समः वर्णस्वरः वामसन्तानः इत्युक्तशिक्षाध्यायः सहनौ यशः ब्रह्मवर्चसम् अथ तस्सगुंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् महासदुंहिता इत्यादक्षते अथाधिलोकम् पृथिवी पूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्धिः वायुः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यपूर्वरूपम् अन्ते वास्योत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्या अथाधिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधरापूर्वरूपम् उत्तराहणुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम्
इत्यध्यात्मम् इति मामः सगुंहिता महासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनाम्नाद्येन सुवर्गेण लोकेन यश्छन्दता वृषभो विश्वरूपः छन्दोभ्यो धमृता सम्बभूव तमेन्द्रो मेधजा स्पृणोतु वृदस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विष्णुवम् ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय अहं देवि तन्वाणा कुर्वाणाचीरमात्मनः सागुंसि मम गावस्य अन्नपाने च सर्वदा मे श्रियमावः लोमशां पशुभिः सह स्वाहा रामायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशो जने दानि स्वाहा श्रीजानवस्य सोदानि स्वाहा अन्त्वा भग प्रविशानि स्वाहा समभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहन्त्वयिमृजे स्वाहा यथा प्रवतायन्ति यथा मतहर्जरम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा अधिवेशोऽसि प्रमावाहि प्रमापद्य स्वाहा भूर्भुवः सुवरिति वा एतास्तिस्रो व्याहृतयः सामोऽस्मै तान् चतुर्थी महाजमस्य प्रवेदयते इति तद्ब्रह्म आत्मा अङ्गान्यन्य देवताः इति वा अयं लोकः भुव इत्यन्तरिक्षम् सुवरित्यसो लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः इति वायुः सुवरित्यादित्यः इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते इति वार्चः भुव इति सामानि वरिति यजुगुंषि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदामहीयन्ते भूरिति वै प्राणः भुवगित्यपानः सुमरितु यानः इत्यन्नो अन्नेन वाव सर्वे प्राणमहीयन्ते एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद वेद ब्रह्म सर्वेऽस्मै देवा बलिभावहन्ति तज एषो तरहृदय आकाशः अस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण
योनिः यत्र सौकेशान्तो विवर्तते शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भगिति भाजो वरित्यादित्ये भागिति ब्रह्मणि प्रतिस्वर आज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः तत्कतो भवति आकाशशरीरम् ब्रह्मा सत्यात्मप्राणारामम् मन आनन्दम् शान्ति समृद्धममृतम् इति नित्यन्तरिक्षम् ज्योतिषो वाम् दरदिशा अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि भवोदधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मा प्राणो व्यानोपान उदान समानः श्रोत्रम् मनोवाक् चर्ममागुंसगस्नाव स्थिमज्जा तदधिविधाय ऋषिरवोचत् तं वा इदगो सर्वं नैव भान्तग्रस्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्मव अप्यश्रवजन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि च गुं सन्ति ओमित्यध्वर्युप्रतिहरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नः ब्रह्मोपा प्रवनीति ब्रह्मैवोपाप्नोति प्रदञ्जस्वाध्याय प्रवचने च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च ज्ञयस्य स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजाच स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः वैदि तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति न कोमौ द्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्त्यप्रङ्गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि विनपुंसवर्चसं सुमेधा अमृतोक्षितः त्रिसङ्गो वेदानुवचनम् वेदमनूच्याचार्योऽन्ते वचिनमनुषास्ते सत्यं वद धर्मञ्चर स्वाध्यायान्मा प्रमदा आचार
प्रजापत्य प्रजातन्तुं मा व्यवच्छेत्सेः चान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव नान्यावद्यानि कर्माणि तानि सेवितव्यानि इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि स्मच्छेयागुंसो ब्राह्मणाः तेषां ध्वजासने न प्रत्वदितव्यम् श्रद्धया देयम् अश्रद्धया देयम् धिया देयम् प्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कल्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः महर्षिणः युक्ता आयुक्ता अरूक्षधर्मकामाः स्युः तथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः आभ्यादेषु एतत्र ब्राह्मणाः महर्षिणः युक्ता आयुक्ता अरूक्षधर्मकामाः स्युः तथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष उपदेशः एषा वेदोपनिषद् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम्
सभूमिम् विश्वतो वृत्वा अत्यलिष्ठद्दशाङ्गुलम् पुरुषनागुम् दियज्ञिरे तस्मात् ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ